एतेन शिष्टापरिग्रहाः अपि व्याख्याताः। शिष्टाः परिशिष्टाः अपरिग्रहाः न विद्यते वेदपरिग्रहाः येषां ते अपरिग्रहाः शिष्टाश्च अपरिग्रहाश्च शिष्टापरिग्रहाः एतेन वेद अपरिगृहीत सांख्य पक्ष क्षपणेन वेद अपरिगृहीतः सांख्य पक्षः तस्य पक्षस्य श्रवणेन तस्य पक्षस्य क्षपणेन परिशिष्टाः ये वेद अपरिगृहीताः न विद्यते वेद परिग्रहः येषां ते वेद ते अपरिग्रहाः इत्युक्तं किल बहुरी समासः अपरिग्रहः इत्यस्य न परिग्रहः अपरिग्रहः इति विग्रहे कश्चित् क्लेशः परिग्रहः ग्रहधातोः उपरि घञ् प्रत्ययः ग्रहधातुः तदुपरि घञ् प्रत्ययः ग्रहः इति रूपं भवति आदेश पदवत् तत्रापि करणेन तत्र कर्मणि घञ् भवति किल अतः क्लेशः तथा नास्ति परिग्रहशब्दस्य परिगृहीतः इत्यर्थः न परिगृहीतः अपरिगृहीतः अपरिग्रहः इति वक्तुं शक्यते परन्तु भाष्यकारेण किमर्थं तथा उक्तम् इति चेत् स्पष्टतार्थम् उक्तम् तथैव वक्तुं शक्यते पश्यामः तत्र परिशिष्टाः ये वेद अपरिगृहीताः कणभक्ष अक्षपाद क्षपणक भिक्षुपक्षाः क्षपिताः अयमेव न्यायः कणभक्षस्य अक्षपादस्य क्षपणकः इति कस्य नाम जैनः भिक्षुः नाम बौद्धः तेषां पक्षाः अनेनैव न्यायेन क्षपिताः वेदितव्याः तत्र शाङ्करे शिष्टैः अपरिगृहीताः इति व्याख्यानं कृतमस्ति शाङ्करे शिष्टैः अपरिगृहीताः इति व्याख्यानं कृतमस्ति तद् व्याख्यानम् अत्र नेष्यते तर्हि सन्न्यायः एव अत्र यदि अनुवर्तते अधिकरणान्तरं किमर्थम् इति चेत् अधिकाशङ्का तत्र कणभक्ष अक्षपाद क्षपणक भिक्षुपक्षेषु परमाणुकारणवादे संवादः वर्तते एते सर्वेपि परमाणुकारणतावादिनः एते सर्वेपि परमाणुकारणतावादिनः अतः तर्कस्य अप्रतिष्ठितत्वं वक्तुं न शक्यते परस्परप्रतिघातेन यद् अप्रतिष्ठितत्वम् उक्तं तद् अप्रतिष्ठितत्वम् अत्र वक्तुं न शक्यते इति शङ्का तत्र समाधानं सत्यं परमाणुकारणतावादे एतेषां संवादः अस्ति चेदपि परमाणुकारणतावादे एतेषां संवादः अस्ति चेदपि तर्कमूलाः किल एते पक्षाः तर्कमूलाः एते पक्षाः इति कृत्वा परमाणुकारणत्ववादेपि अवान्तरविचारः भवितुमर्हति शून्यात्मकत्वं वदन्ति केचित् शून्यात्मकत्वाभावं वदन्ति अनन्तरं ज्ञानात्मकत्वं वदन्ति योगाचाराः अर्थात्मकत्वं वदन्ति तार्किकादयः क्षणिकत्वं वदन्ति बौद्धाः नित्यत्वं वदन्ति तार्किकाः अनेकान्तत्वं वदति जैनः एकान्तत्वं वदति नैयायिकादिः एवं सत्यत्वं वदति नैयायिकः असत्यत्वं वदति योगाचारः बाह्यपदार्थानाम् असत्यत्वं वदति सः एवं विसंवादः अवान्तरभूतः वर्तते इति कृत्वा
तत्र अप्रतिष्ठितत्वं वर्तते एव इति अप्रतिष्ठितत्वशब्देन परस्परव्याहतिः उच्यते। अत्र एकान्तत्वं नाम जैनमते अनेकान्तत्वम् उच्यते। अनेकान्तत्वं नाम तत्र एकान्तः इत्यस्य अर्थः एकान्तत्वं नाम एकरूपत्वं। परमाणुः एकरूपः, परन्तु जैनाः एवं वदन्ति परमाणु ते अनेकान्तवादिनः स्याद्वादः इत्युच्यते किल, अस्तित्वं नास्तित्वं सर्वत्र वर्तते इति स्पष्टतया वक्तव्यं चेत् वदामि। अनेकान्तत्वं नाम बहुस्वभावत्वम्। पश्यन्तु, सत्त्वम् असत्यं, नित्यत्वम् अनित्यत्वं, भिन्नत्वम् अभिन्नत्वम्, एतत् सर्वं एकत्रैव स्वीक्रियते, तदेव अनेकान्तिकत्वम्। भिन्नत्वम् अभिन्नत्वम्, सत्यत्वम् असत्यत्वम्, सत्त्वम् असत्त्वम्, नित्यत्वम् अनित्यत्वम्। परमाणूनां नित्यत्वमपि अस्ति, अनित्यत्वमपि अस्ति, तदेव अनेकान्तवादः। सर्वदा उच्यते अनेकान्तवादः इत्युक्तौ जैनमतं। वृषलपर्णये जैनभक्ता जपन्तु इत्युच्यते आचार्यैः। तत्र किं भवति, स्याद्वादः परिहस्यति चेत् वृषलपर्णये जैनभक्ताः जपन्तु इति। वृषलानां शूद्राणां परिणयः भवति किल, तत्र कश्चित् पुरोहितः ब्राह्मणः भवति, सः ज्ञाता न भवति। किं करोति, ज्ञाता न भवति चेत् किमपि तेन कर्तव्यम्, अन्यथा ते तु नाभ्युपगच्छन्ति। विवाहप्रकरणे किमपि कर्तव्यं किल, किमपि अकृत्वा पौरोहित्यं तु न भवति। अतः किं करोति, इदं तत्र स्थापय, तद् अत्र स्थापय, इदं स्वीकरो, इदं त्यज, यत्किमपि वदति। तत्र पौरापर्य सम्बन्धं विना यत्किमपि वदति। तदे परिहसति, वृषलपर्णये जैनभक्ताः जपन्तु इति। जैनाः अनेकान्तवादिनः, जैनभक्ताः वृषलपर्णये जपन्तु, तत्रैव परस्पर असम्बन्धः कथनं भवति। अस्तु, भोक्त्रापत्यधिकरणम् इत्यधिकरणं पूर्वमेव न तु दृष्टान्तभावात् इत्यत्र उपपादयिष्यते इत्युक्तम्। शरीरगताः धर्माः शरीरिणी न प्रसज्यन्ते भवतु, परन्तु शरीरसम्बन्ध वशात् तत्र केचित् दोषाः भवेयुः किल शरीरिणी। अयं विषयः संभोगप्राप्तिर्चेन्न वैशेष्यादित्यत्र उक्तम्। हेतुवैशेष्यात्, वैशेष्यात् नाम हेतुवैशेष्यात्, वैशेष्यं विशेषः, हेतुविशेषः, कर्मसम्बन्धः इति हेतुः। यद्यपि भगवान् हृदयायतने वर्तते, तथापि तस्य संभोगप्राप्तिः न। संभोगो नाम तत्र सुख अनुभवः नास्ति, कुतः कर्मसम्बन्धः नास्ति इत्युक्तम्। अत्रापि अयं विषयः उच्यते। तद्दृष्टान्तभावः इत्यत्र शरीरसम्बन्धप्रयुक्तः, शरीरगतधर्माः शरीरिणी
प्रसज्जन्ते इति पूर्वक्षं विधाय न तु दृष्टान्तभावादित्यनेन समाहितं भगवता बादरायणेन। अत्र तावत् शरीरसंसर्गप्रयुक्तदोषाः भवन्तु भगवति इति प्रश्नः क्रियते। इयमेव सङ्गतिः, नवलक्षणत्वाधिकरणेन सङ्गतिः। मध्ये एकम् अधिकरणम् आसीत् किल, तस्य अधिकरणेन तेन अधिकरणेन सङ्गतिः नास्ति। भोक्त्रापत्तेः अविभागश्चेत् भोक्तृत्व आपत्तेः अविभागश्चेत्, अविभागः नाम स्वभावविभागाभावः। स्वभावविभागः न भविष्यति। जीवस्य अयं स्वभावः, ब्रह्मणः अयं स्वभावः इति स्वभावविभागः न भवति इति पूर्वपक्षः। समाधानं स्याल्लोकवत् भवितुमर्हति, लोकवत् इति। अतः स्वारस्यम् सिद्धान्ति हेतुर्नोक्तः, लोकवत् इत्येव उक्तम्, दृष्टान्ते एव उक्तः। तथा अन्यत्र अपि कुत्रचित् अधिकरणे व्यतिहारः विशिंसन्ति इतरवत् इति वा कुत्रचित् न तु उपलब्धिवति इति अन्यस्मिन् अधिकरणे यत्साक्षात् ब्रह्म इति उपनिषद्वाक्यमाश्रित्य विचारः कृतः तृतीयाध्याये। तत्र न तु उपलब्धिवत् इति दृष्टान्तमात्रमेव उक्तं सिद्धान्ते। अत्रापि स्यात् लोकवत् इत्येव उक्तमस्ति। पूर्वस्मिन् अधिकरणे अपि दृष्टान्तभावात् दृष्टान्तभावादि हेतुः उक्तः, पञ्चमी विभक्ति अस्ति किल, तत्र दृष्टान्तः वर्तते इति। तद्वत् इति तु नोक्तं किल, दृश्यते इति पूर्वपक्षः, दृश्यते इति सिद्धान्तसूत्रं। दृश्यते तु तत्र दृश्यते तु इत्यत्र तु शब्देन तत्र किम् उक्तमस्ति, परिवर्तनमेव उक्तं पूर्वपक्षात् परिवर्तनं। भो दृश्यते तु इत्यत्र तु शब्दात् पक्षाः परिवर्तते इत्युक्तं, परन्तु दृश्यते इति तु युक्तिः। दृश्यते इति तु दृष्टान्तः नास्ति। दृष्टान्तकथनमेव अस्ति चेत् तत्र एवं भवितुमर्हति। पश्यामः, पुनरपि साङ्ख्यप्रत्यवतिष्ठते। यदुक्तं स्थूलसूक्ष्मचैचिद्वस्तुशरीरस्य परस्य ब्रह्मणः कार्यकारणरूपत्वात् जीवब्रह्मणोः स्वभावविभागः उपपद्यते इति। स्वभावविभागः उपपद्यते इत्युक्तं, स तु विभागः न सम्भवति। अयं विभागः वक्तुं न शक्यते इति। कुतः? ब्रह्मणः सशरीरत्वे तस्य भोक्तृत्वापत्तेः। तत्र सशरीरस्य भोक्तृत्वम् उक्तमस्ति श्रुतौ। न वै शरीरस्य ततः प्रियाप्रियोरपहतिरस्ति। सशरीरत्वं भोक्तृत्वे नियामकम् उक्तं। तर्हि सशरीरत्वे जीवस्य इव ईश्वरस्यापि सशरीरत्वप्रयुक्तसुखदुःखयोर्भोक्तृत्वम् अवर्जनीयम् इति। तत्र सिद्धान्ती शङ्कते संभोगप्राप्तिरित्येन वैशेष्यादिति सूत्रम्। संभोगप्राप्तिः इति चेत् न वैशेष्यादिति सूत्रे ईश्वरस्य भोगप्रसङ्गपरिहारः उक्तः। ईश्वरस्य भोगप्रसङ्गः कृतः, तस्य परिहारः उक्तः। तर्हि पुनः किमर्थं शङ्कते इति तत्र उच्यते। तत्र किम् उक्तम्? उपास्यतया हृदयायतने सन्निहितः सः शरीरान्तरवर्तित्वमात्रेण भोगप्रसङ्गः पृष्टः। शरीरान्तरवर्तित्वमात्रेण भोगः आपादयितुं न शक्यते, कर्मसम्बन्धः
हेतुः तत्र इति समाहितम्। इह तु शरीरान्तर्वर्तित्वमात्रेण प्रश्नः न क्रियते। शरीरान्तर्वर्तित्वमात्रेण प्रश्ने कृते समाधानम् अन्यत् उक्तम्। इदानीं शरीरित्वप्रयुक्तः तत्र दोषः आपाद्यते। इह तु जीववद् ब्रह्मणोऽपि सशरीरत्वे तद्वदेव सुखदुःखयोः भोक्तृत्वप्रसङ्गः दुर्वारे इत्युच्यते। भेदः वर्तते। शरीरान्तरवर्तित्वम् अन्यत् सशरीरत्वात्। पश्यतु, कश्चित् जनः गृहे वर्तते, परन्तु सः गृहस्वामी न भवति। गृहे यस्य कस्यापि भागस्य किमपि नाशः भवति, छेदः भवति, भेदः भवति, सः किं करोति? ओ एवं भवति वा? गृहस्वामिनः सविधे वदति, एवं भवति, तस्य परिष्कारः क्रियताम्। सः परिष्कारं न करोति, अयं गच्छति, ओ तद्गृहम् एवं जातम् इति तस्य तु क्लेशः न भवति। परन्तु यः गृहस्वामी भवति सः तथा त्यजति वा? ओ एवं जातं वा, अस्य परिष्कारकार्यः। एवञ्च शरीरान्तरवर्तित्वमात्रेण तस्य भोगप्रसङ्गः कृतः पूर्वम्। इदानीं सशरीरत्वात् भोगप्रसङ्गः आपाद्यते। तदेव वदति, सशरीराणां जीवानां शरीरगतबालत्वस्थविरत्वादिविकाराः यद्यपि न सम्भवन्ति। शरीरगतदोषाः जीवात्मनि यद्यपि न भवन्ति, परन्तु शरीरधातुसाम्यवैषम्यनिमित्त सुखदुःखयोगः भवति किल। शरीरेषु सप्तधातवः भवन्ति, सप्तधातवः भवन्ति किल। त्रिधातु वा? तत् सप्तधातु त्रिमलं वियोनि, तत् सप्तधातवः वर्तन्ते। धातूनां तत्र किं भवति, उच्चावचरूपेण वा तत्र साम्य वैषम्य वशात् सुखदुःखयोगः वर्तते। तद्वत् अस्यापि भवतु। श्रुतिरपि वर्तते, न वै सशरीरस्य सतः प्रियाप्रिययोः अपहतिरस्ति। अशरीरं वावसन्तं न प्रियाप्रियस्पृशतः इति। अतः सशरीरब्रह्मकारणवादे जीवेश्वरस्वभावविभागः वक्तुं न शक्यते इति कृत्वा केवलब्रह्मकारणवादः यदि स्वीक्रियते तर्हि ब्रह्मण एव परिणामः प्रसजति। मृतः सुवर्णादिवत्, मृधः घटादिवत्, सुवर्णस्य रुचकादिवत् जगदाकारेण परिणामः केवलं ब्रह्मवादे स्वीकार्यः। तथा सति जगद्गताः तत्र पुरुषार्थाः सर्वेपि ब्रह्मणः प्रसज्येरन्। केवलब्रह्मवादे साक्षात् परिणामः प्रसजति। सशरीरब्रह्मकारणतावादे ब्रह्मणा सशरीरत्वप्रयुक्तदोषाः भवेयुः। अतः साङ्ख्यमतमेव साधीयः। साङ्ख्यमतम् आश्रियतां प्रधानकारणवादः एव ज्यायां भवतु इति। अत्रोत्तरं स्याल्लोकवत् इति। स्यादेव विभागः जीवेश्वरयोः। तत्र जीवस्य शरीरधातुसाम्यवैषम्यकृतं सुखदुःखभोक्तृत्वमस्ति किल, तत् सशरीरत्वप्रयुक्तं नास्ति। पुण्यपापरूपकर्मकृतं, पुण्यपापवशात् तस्य भोक्तृत्वं भवति। तत् शरीरस्वामित्वप्रयुक्तं न, अथवा शरीरनियामकत्वप्रयुक्त न। शरीरनियामकत्वं, शरीरस्वामित्वं वा सशरीरत्वं, सशरीरत्वं
तत्प्रयुक्तं भोक्तृत्वं नास्ति। भोक्तृत्वं तावत् पुण्यपापकृतम्। न वै सशरीरस्य इति श्रुतिरस्ति किल चेत् प्राकृतशरीरविषयं तत् इदं तु बहुवारम् उक्तं। तत्र प्राकृतशरीरं यावत्पर्यन्तम् अस्ति तावत्पर्यन्तं प्रियाप्रिययोः अपहतिः नास्ति। स एकधा भवति त्रिधा भवति। स यदि पितृलोककामः भवति स तत्र पर्येति जक्षत्क्रीडं रवमाणः इत्यादि श्रुतिः कर्मबन्धविनिर्मुक्तस्य आविर्भूतस्वरूपस्य सशरीरस्य एव अपुरुषार्थगन्धाभावं बोधयति। स तत्र पर्येति इत्यस्ति। पर्येति नाम प्रदक्षिणं करोति इति अर्थवर्णनं क्रियते। शरीरं विना मुक्तः कथं भगवन्तं प्रदक्षिणीकरोति। एवं स यदि पितृलोककामो भवति सङ्कल्पादेव अस्य पितरः समुत्तिष्ठन्ति। कोऽर्थः? सङ्कल्पादेव अस्य पितरः समुत्तिष्ठन्ति इत्युक्तौ तत्र सशरीरत्वम् अपेक्षितं किल। शरीरस्य तस्य पितृभिः साकम् आनन्दः कः भविष्यति। अनेनापि सशरीरत्वं ज्ञायते। एकधा भवति त्रिधा भवति इत्यत्र शरीरप्रयुक्तत्वमेव प्रकाराणाम् इति निरूपितमन्यत्र। एकधा इत्यत्र धा इति प्रत्ययः वर्तते किल। सः शरीर जीवात्मनः बहुधा भवनं कथं भवितुमर्हति। एवञ्च परमात्मा तावत् अपहतपात्मा। मुक्तस्यैव सशरीरस्य भोगः नास्ति चेत् अपहतपात्मनः परमात्मनः स्थूल सूक्ष्मरूपकृत जगच्छरीरत्वेपि कर्मसम्बन्धगन्धो नास्ति इति नतराम् अपुरुषार्थगन्धप्रसङ्गः। एतेषां कर्मसम्बन्धगन्धः आसीत् तेषां मुक्तानाम्। इदानीमेव ते मुक्ताः। पूर्वं तु तेषां कर्मसम्बन्धः आसीदेव। तदेव लोके जनाः वदन्ति कश्चित् इदानीम् अत्यन्तं शुद्धः भवति शिष्टः भवति चेत् जनाः वदन्ति अहं न जानामि वा एवं पूर्वं कथम् आसीत् सन्ध्यावन्दनमपि नाकरोत् इति जनाः वदन्ति। अत एव आजन्मशुद्धानाम् इति उच्यते। परन्तु दोषः वक्तव्यश्चेत् आजन्मशुद्धत्वेपि तस्य विषये वक्तुं शक्यते। किम् अस्य मातुलः शुद्धो वा अस्य प्रपितामहः सन्ध्यावन्दनं न कृतवान् इति मया श्रुतम्। जनाः दोषैकदृशः पुरोभागिनः इत्यपि वदेयुः। परन्तु अस्माभिः यथा कथञ्चित् भवितव्यं शुद्धतया तावदेव। प्रकृतमनुस्मरामः तत्र कर्मसम्बन्धगन्धो नास्ति इति ग्रन्थेन पूर्वमपि कर्मसम्बन्धः भगवतः नासीत् इति। तस्य नतराम् अपुरुषार्थगन्धप्रसङ्गः लोकवत् इति। तत्र लोके इव इत्यर्थः। राजशासन अनुवर्तिनः जनाः सन्ति। राजशासन अतिवर्तिनः जनाः सन्ति। उभयोरपि राज अनुग्रह निग्रहकृत सुखदुःखयोगः वर्तते। कश्चित् राजशासनम् अनुवर्तते तस्य तु सुखं वर्तते। कश्चित् राजशासनं नानुवर्तते तस्य दुःखं वर्तते। परन्तु शासकः राजा वर्तते किल। तत्र शासन अनुवृत्ति अतिवृत्ति निमित्त सुखदुःखयोः भोक्तृत्वं नास्ति। एते सर्वेपि शरीरिणः। राजापि शरीरी वर्तते। राजापि शरीरी वर्तते। राजापि शरीरी वर्तते। तथापि
तत्र राजशासन अनुवर्तनादिवर्तनाभ्यां तस्य सुखदुःखसम्बन्धः नास्ति इत्येव भाष्यकृता अत्र भणितम्। अत्र किञ्चित् विचारणीयम्। अनन्तरं मया उच्यते द्रविडभाष्यकारस्य वचनं तत्र राजा कश्चित् प्रचुरदन्दशूके घोरे अनर्थसङ्कटेऽपि प्रदेशे वर्तमानः राजा मृगयार्थं वनं गच्छति। प्रचुरदन्तशूक स्थानं तत् दन्तशूकः नाम अत्र दन्तशूकः सर्पो वा दंशमशकादिः मशकादिः दन्तशूकः इति दंशमशकादिः। तत्र तेन उक्तमपि समीचीनं रूढ्या सर्पः इति भावप्रकाशिकायां लिखितं, परन्तु श्रुतप्रकाशिकायां मशकादिपरः एवं व्यजनपदश्रवणात् इति व्यजनेन सर्पः न गच्छति किल। प्रचुरदन्तशूके घोरे अनर्थसङ्कटेऽपि तत्र अनर्थशब्देन सर्पादिः इति क्रियते। अनर्थसङ्कटे प्रदेशे वर्तमानः व्यजनादि अवधूतदेहः व्यजनेन दन्तशूकाः गच्छन्ति। अन्ये आदिशब्देन अन्ये उपचाराः तस्य क्रियन्ते, अन्ये उपचाराः तस्य क्रियन्ते किल। ते उपचाराः गृह्यन्ते आदिशब्देन। तेन अवधूतदेहः तत्र अवधूतदेहः नाम अवधूतदेहः भवतु कोऽर्थः परित्यक्तदेहः अवधूत इत्यस्य परित्यक्तः अवधूत इत्यस्य परित्यक्ते इति किल अर्थः। दन्तशूकात् परित्यक्तः तस्य सम्बन्धः व्यजनादि अवधूतदेहः व्यजनादिना अवधूतत्वं भवति, ते गच्छन्ति। समीचीनम्। अवधूतदेहः इति अवधूतशब्दस्य यद् व्यजनादिना पोषितः इति कोऽपि अर्थः। पोषितः देहः यस्य सः दोषैः न स्पृश्यते, अभिप्रेतांश्च लोकान् पालयति, भोगांश्च गन्धादीन् अविश्वजन उपभोग्यान्। विश्वजन उपभोग्याः भोगाः अस्य न भवन्ति, विलक्षणाः भोगाः अस्य भवन्ति। भोग्यां धारयति तथासौ लोकेश्वरः परमात्मा भ्रमत् स्वसामर्थ्यश्चामरः। स्वसामर्थ्यं चामरः किं करोति? चामरं वा चामरः वा तत्र चामरं इति स्वीकुर्मः। चामरं तावत् किं करोति? अनिष्टनिवारणं करोति। भगवतः चामर उपचारः क्रियते। किमर्थं तस्य किं चामरम् अपेक्षितम् इति कृत्वा क्रियते वा? चामर उपचारः क्रियते चेदेव किञ्चित् वैशिष्ट्यं भवति इति क्रियते वा? तथा नास्ति। तस्य अनिष्टादिकं किञ्चित् भवेत् इति शङ्कया क्रियते। कीटाः मशकाः तत्र ये केऽपि अनिष्ट कीटाः भवेयुः इति। चामराणां भ्रमणं भवति किल, तद्वत् अस्य सुसामर्थ्यमेव चामरसदृशं वर्तते। दोषैः न स्पर्श्यते, रक्षति च लोकान् ब्रह्मलोकादीन् भोगांश्च अविश्वजन उपभोग्यान् धारयति इति। अविश्वजन उपभोग्यान् भोगांश्च धारयति प्राप्नोति तथा। तत्र कश्चित् अंशः उच्यते। इदं द्रविडभाष्यवचनं यदि दृश्यते किं लक्ष्यते?
एक प्रदेश अंतर्वर्तित्वेपि राज्ञः परिजनानां च भेदः वर्तते। परिजनाः सुखदुःखभागिनः, राजा सुखदुःखभागी नास्ति, तादृशसुखदुःखभागी नास्ति। प्रदेशः शरीरस्थाने स्वीकृतः। एकप्रदेश अन्तर्वर्तित्वमात्रेण उभयोः साम्यं नास्ति द्रविडभाष्यकारेण उक्तम्। अत्र किम् उक्तं भाष्यकारेण शरीरत्वमात्रेण शासके राज्ञपि इत्यस्ति। किं लेखनीयम्? राज्यान्तर्वर्तित्वमात्रेण शासके राज्ञपि इति किं लेखनीयम्? शरीरित्वमात्रेण इति कुतः लिखितम्? प्रश्नः ज्ञायते वा? एवं किल लेखनीयम्? अत्र न शरीरित्वमात्रेण शासके राज्ञपि इत्यस्ति किल। शरीरित्वमात्रेण इत्यस्य अर्थः मनुष्यत्वमात्रेण इत्येव। मनुष्यत्वमात्रेण इत्येव। वस्तुतः शरीरसम्बन्धमात्रेण इति अत्र न विवक्षितम्। दृष्टान्ते तु न विवक्षितं किल। दृष्टान्ते शरीरित्वं न विवक्षितम्, राज्यान्तर्वर्तित्वं विवक्षितम्। शरीरित्वमात्रेण मनुष्यत्वमात्रेण इत्यर्थवर्णनं कृतमस्ति। अत्र एवं समाधानं कृतम्। उभयलिङ्गाधिकरणे श्रुतिमादाय समाधानं कृतम्। अयमेव प्रश्नः उभयलिङ्गाधिकरणे आगच्छति। तत्र श्रुतिमादाय समन्वयः कृतः, अत्र लोकन्यायमादाय समाधानं कृतम् इति स्थितिः। अत्र मृत्सुवर्णादिवत् ब्रह्मस्वरूपपरिणामः नैव अभ्युपगम्यते अविकारत्वनिर्दोषत्वादिश्रुतेः सत्त्वात्। ब्रह्मणः अविकारत्वं श्रूयते, निर्विकारत्वं श्रूयते। तथा सति केवलं ब्रह्मकारणत्ववादः वक्तुं न शक्यते। यत्तु परैः, तत्र परैः ब्रह्मकारणवादे इत्युक्तम्। परे नाम शाङ्करः। शाङ्करैः एवं व्याख्यानं कृतं। ब्रह्मणः कारणत्वे भोक्तृभोग्यविभागाभावः इति प्रश्नः कृतः। ब्रह्म कारणं चेत् अयं भोक्ता इदं भोग्यम् इति विभागः न स्यात् इति प्रश्नं विधाय फेन तरंग न्यायः तत्र उपात्तः। समुद्र फेन तरंग न्यायः तत्र उपात्तः। फेन तरंग बुद्बुद न्यायः यादवप्रकाशपक्षे। फेन तरंग बुद्बुदवत् इति यादवप्रकाशपक्षे उच्यते। पूर्वम् आगतं वदत् नागतं। यादवप्रकाशपक्षः अनन्तराधिकरणे आगच्छति। अत्र तु समुद्र फेन तरंग दृष्टान्तः। तत्र किं भवति? समुद्रः तत्रैव फेनः वर्तते। फेन नाम नोरै, तरंगः नाम न्यायकालः। समुद्रः फेनः तरंगाश्च भिन्नाः वा? न भिन्नाः, परन्तु तत्र विभागः दृश्यते किल। तद्वत् भोक्तृभोग्यविभागः वर्तते इति तैरुक्तं। समुद्रस्थाने ब्रह्म, समुद्रस्थाने ब्रह्म अथवा एवं समुद्रस्थाने ब्रह्म फेन तरंग इत्यस्ति किल। फेनस्थाने भोक्ता, तरंगस्थाने भोग्यं प्रकृतिः इति तैः उक्तं। तदयुक्तम् इति। तत्र ब्रह्म
शक्ति विशिष्टम कारणम, ब्रह्म अविद्या विशिष्टम कारणम, ब्रह्म उपाधि विशिष्टम कारणम इति पक्षत्रयं वर्तते। ब्रह्म शक्ति विशिष्टम कारणम इति यादव प्रकाश पक्षः, अविद्या अंतर्भावेण कारणमिति शांकर पक्षः, उपाधि विशिष्टम ब्रह्म कारणमिति भास्कर पक्षः। एवं पक्षत्रयेपि एवं आक्षेय परिहारौ न संगच्छेते। कथं चेत् तेषां पक्षे किमुच्यते, शक्ति अविद्या उपाधि विशिष्टं यदस्ति तद् भोक्ता इत्युच्यते, तत् भोक्तृ इत्युच्यते, उपाधिः भोग्यम् इत्युच्यते। का अनुपत्तिः? विभागः न स्यात्, भोक्तृभोग्य विभागः न स्यात् इति प्रश्न एव नास्ति। उपाधिर्भोग्यः, उपाधिर्वा अविद्या वा शक्तिर्वा भोग्य, तदुपहितं ब्रह्म भोक्तृ, शुद्धं ब्रह्म भोक्तृ न भवति इति किल तेषां सिद्धान्तः। तत्र भोक्तृभोग्य विभागाभावः कथं प्रष्टुं शक्यते? विलक्षणयोस्तयोः परस्परभावापत्तिः हि न सम्भवति। तत्र विलक्षणयोः तयोः परस्परभावापत्तिरपि आपादयितुं न शक्यते। तत्र उपाधेः ब्रह्मणश्च परस्परं वैलक्षण्यं वर्तते, परस्परभावापत्तिः। ब्रह्म उपाधि स्यात्, उपाधिर्वा ब्रह्म स्यात् इति आपत्तिः कर्तुं न शक्यते। स्वरूपपरिणामस्तु तैरपि नाभ्युपेयते, स्वरूपपरिणामः तैरपि न स्वीक्रियते। न कर्म अविभागादित्येन अनादित्वादिति क्षेत्रज्ञान तद्गतकर्मणाञ्च अनादित्वप्रतिपादनात् पूर्वमपि उक्तं। न कर्म अविभागादित्येन अनादित्वात् उपपद्यते इत्यपि उपलभ्यते चेत् तदानीं कर्म नास्ति, अविभागात् इति पूर्वपक्षं विधाय अनादित्वात् तत्र अनादित्वादित्यनेन किमुक्तं, जीवस्य अनादित्वात् इत्युक्तं किल। तत्र उच्यते क्षेत्रज्ञानां तद्गतकर्मणाञ्च अनादित्वं तैरपि प्रतिपादितं तस्मिन् सूत्रे। एवञ्च स्वरूपपरिणामः तैरपि वक्तुं न शक्यते, एतैः त्रिभिरपि वक्तुं न शक्यते। तदेव अनन्तरं स्वरूपपरिणामः अभ्युपगम्यते किल यादवप्रकाशेन इति चेत् तत्पक्षेपि भोक्तृभोग्य अविभागाशङ्का कस्यापि न भवति। यथा मृदा घटशरावादिकं जायते, मृदा घटशरावादिकं जायते, तत्र अयं घटः अयं शरावः इति विभागः न ज्ञायते वा? न ज्ञायते वा? तद्वत् ब्रह्मणः एव स्वरूपस्य परिणामं स्वीक्रियते चेदपि भोक्तृभोग्य विभागाभावशङ्का न भवति किल। मृत्सुवर्णादिषु तत्र एवं विभागाभावशङ्का अस्ति वा? नास्ति। स्वरूपरिणामपक्षे तु ब्रह्मण एव भोक्तृभोग्यत्वापत्तिरिति बहु असामञ्जस्यं। यादवप्रकाशपक्षे ब्रह्मणः एव भोक्तृत्वं स्यात्, अपुरुषार्थगन्धः स्यात्, ब्रह्मण एव भोग्यत्वं, विकाराः स्युः इति पुनरपि असामञ्जस्यमेव। अभ्युपगम्यदूषणः इत्युक्तं स्वरूपपरिणामवाक्यम्। तदेव अभ्युपगमेपि स्वरूपपरिणामः स्वीक्रियते चेदपि वारणं न भवति। यादवप्रकाशमते तत्र शक्तिविशिष्टं ब्रह्म जगद्रूपेण परिणमते इति अङ्गीक्रियते, किन्तु ब्रह्म शक्तिरूपेण परिणमते इति न उच्यते। अत्र प्रश्नः स एव खलु, उपाधिरूपेण ब्रह्मैव परिणमति वा शक्तिरूपेण? तथा नोक्तं किल अत्र, तथा नोक्तम्।
विलक्षणमेव तयोः इत्येन तत्र उपाद्यादेः ब्रह्मणश्च भेदस्तु सर्वैरपि स्वीकर्तव्यः। एवं भेदः वर्तते एव। उपाधिरूपेण ब्रह्म एव परिणमते वा इति प्रश्नः। तथा प्रश्नः नास्ति अत्र, तथा प्रश्नः नास्ति। भवतां पक्षे उपाधिविशिष्टं ब्रह्म परिणमते, उपाधिस्तावत् भोग्यम्, उपाधिविशिष्टं ब्रह्म भोक्तृ, शुद्धं ब्रह्म भोक्तृ न इति व्यवस्था अस्ति किल, तर्हि प्रश्नः कथम् आगतः इत्येव उच्यते। प्रथमं तैरनङ्गीकारात् इत्युक्तम्, अङ्गीकारेति इत्यनेन अनङ्गीकारात् कुतः उक्तम्? स्वरूपपरिणाम अभ्युपगमेऽपि इत्युक्तं किल, स्वरूपपरिणामः तैः नाङ्गीक्रियते किल, तैः नाम तत्र शक्ति अविद्या उपाधिपैतस्ति इत्यस्ति किल, तर्हि कः प्रश्नः भवताम्? अत्र स्वरूपपरिणाम अभ्युपगमेति इति तु न विशिष्य यादवप्रकाशपक्षदूषणम् इति वक्तुं न शक्यते। यादवप्रकाशपक्षे दूषणं स्वरूपपरिणाम अभ्युपगमेपि स्वरूपपरिणामः स्वीक्रियते चेदपि स्वरूपपरिणामस्तु तैरपि नाभ्युपगम्यते इत्यनेन तेषां मध्ये अन्यैः नाभ्युपगम्यते इत्यर्थः। यादवप्रकाशस्तु अभ्युपगच्छति, अनन्तरं स्वरूपपरिणाम अभ्युपगमेऽपि। अत्र स्वरूपपरिणामस्तु कस्य केन रूपेण चेत् ब्रह्मणः शक्त्यादिरूपेण स्वरूपपरिणामः अस्ति वा इति प्रश्नः खलु। स तु पक्षः यादवप्रकाशेन न स्वीकरोति, ब्रह्म एव शक्तिरूपेण परिणमते वा इति। तथा केनापि नोक्तम् विलक्षणयोस्तयोः इति। तर्हि कार्यं किं तत्र शक्त्युपनीतं ब्रह्म परिणमति चेत् केन रूपेण? जगद्रूपेण। तदेव भोग्यं भवति किल, कथम् उपादेः भोग्यत्वम् उक्तं तर्हि? एवं कारणम् उपाधिः शक्तिरूपेण परिणमते इति कुत्रापि नास्ति। तदेव अभ्युपगमेति किरण तदा एवं मया एवं गृहीतमस्ति। तत्र स्वरूपपरिणामस्तु तैरपि नाभ्युपगम्यते इति ग्रन्थः। तैरपि इत्यत्र त्रिभिरपि नाभ्युपगम्यते इति वक्तुं न शक्यते। यथा श्रुतप्रकाशिकानुसारे महाप्रकाशिकानुसारे कुदृष्टित्रयाभिहितानां त्रयाणां परामर्शादिति भावः इति महाप्रकाशिकायाम् उक्तम्। अतः त्रयाणां परामर्शः अत्र कृतः वर्तते। तर्हि यादवप्रकाशस्य पूर्वं परामर्शः कृतः एव। अनन्तरं स्वरूपपरिणामस्तु तैरपि नाभ्युपगम्यते इति कथनेन यादव तैरपि त्रिभिरपि इति अर्थः। तत्र यादवप्रकाशस्तु अङ्गीकरोति किल इति चेत् तद्व्यतिरिक्ताः तैरपि इत्यनेन स्वीक्रियते, तद्व्यतिरिक्ताः तैरपि इत्यनेन स्वीक्रियन्ते। स्वरूपपरिणाम अभ्युपगमेऽपि स्वरूपपरिणामः यदि स्वीक्रियते तत्पक्षेऽपि इति अर्थवर्णनं कर्तव्यम्। श्रुतप्रकाशिकायाम् अभ्युपगम्यदूषणमाह इत्यस्ति। अभ्युपगम्यदूषणमाह इति कथनं तत्र मतत्रयस्यापि अत्र अनुवादः न कृतः इति मत्वा श्रुतप्रकाशिकायां पक्षद्वयमपि उक्तमस्ति। शक्ति अविद्या उपाधीनां त्रयाणामपि वाचकः अत्र उपाधिशब्दः इत्युक्तं प्रथमतः। यद्वा उपाधिशब्देन अचितंशो विवक्षितः उपहितब्रह्मणा भोक्तृत्वम् उपाधेर्भोग्यत्वमश्च अस्तु, तेन किम् आयाति? एकस्मिन् पक्षे त्रयाणापि स्वीकारः, त्रयाणापि स्वीकारः, परन्तु पक्षद्वयेपि त्रयाणापि स्वीकारः वर्तते। अभ्युपगम्य इत्यस्य अर्थः यादवप्रकाश अभिहित स्वरूपपरिणामः स्वीक्रियते चेदपि इत्येव अर्थः। अन्यः अर्थः अत्र वक्तुं न शक्यते इति मम भाति। तदनन्यत्वम् आरम्भणशब्दादिभ्यः। इदम् आरम्भणाधिकरणम्। तत्र भाष्ये अति बृहदधिकरणम्, समन्वयाधिकरणसदृशं वा तदपेक्षया दीर्घतरं वा
अत्र वैशिष्ट्यं किमिति चेत् बहवः सिद्धान्ताः अत्र उच्यन्ते। के सिद्धान्ताः अत्र उच्यन्ते? नैयायिकसिद्धान्तः, नैयायिकसिद्धान्तो नाम तार्किकसिद्धान्तः, वैशेषिकसिद्धान्तः अत्र उच्यते। वैशेषिका एव प्रधानपूर्वपक्षिणः अस्य अधिकरणस्य। तत्र जीव अविद्यावादः अत्र उच्यते, ब्रह्माज्ञानवादः अत्र उच्यते, भास्करपक्षस्य विवरणं वर्तते। यद्यपि समन्वयाधिकरणे यथा भाष्ये भास्करपक्षस्य विवरणं तथा नास्ति, परन्तु भास्करपक्षविवरणं वर्तते, यादवप्रकाशपक्षविवरणं वर्तते। शाङ्करपक्षस्य तत्र जीवाज्ञानवादः ब्रह्माज्ञानवादः इति तत्तद्वादमुखेन निरूपणम् इव अधिकमपि निरूपणं वर्तते शाङ्करपक्षस्य। सिद्धान्ते स्वपक्षस्य वर्णनकाले केचित् नूतनाः प्रमेयाः भगवता अत्र निरूप्यन्ते कारणत्वविषये। अतः इदम् अधिकरणम् अस्माकं सिद्धान्तस्य अत्यन्तं मुख्यमधिकरणं वर्तते। असदिति चेन्न प्रतिषेधमात्रत्वात् इति सूत्रम्। तत्र किम् उक्तम्? भगवता सालक्षण्य नियम प्रतिषेधमात्रम् अभिप्रेतम्, द्रव्यांतरत्वं न द्रव्यांतरत्वम् अभिप्रेतम् इति भाष्यपङ्क्तिः। तेन किम् आगतं? कार्यकारणयोः एकद्रव्यत्वं भाष्यकृतिष्ठम्। इष्टं तद् अभ्युपगत्य भगवता बादरायणेन ब्रह्मणः जगत्कारणत्वम् उक्तम्। सालक्षण्य नियम प्रतिषेधः उक्तः, विलक्षणयोरपि कार्यकारणभावः भवितुमर्हति इत्युक्तम्, परन्तु एकद्रव्यत्वं तु स्वीकृतमेव कार्यकारणयोः। इदानीं तदनन्यत्वम् आक्षिप्य समाधीयते। अत्र ऐक्यमिति शब्दः नास्ति, अनन्यत्वमिति शब्दः एव वर्तते। तदनन्यत्वम् आरम्भणशब्दादिभ्यः इति। अत्र यथा सौम्येकेन उत्पिण्डेन सर्वं मन्मयं विज्ञातं स्यात्, वाचारम्भणं विकारो नामधेयम् इत्यादि वाक्यानि विषयवाक्यत्वेन स्वीकर्तव्यानि। प्रधानपूर्वपक्षिणः कारणादाः वदन्ति कारणात् कार्यस्य अनन्यत्वं न सम्भवति। तत्र दश हेतवः उच्यन्ते। विलक्षणबुद्धिबोध्यत्वम् एकः हेतुः। आचार्यैस्तु न्यायसिद्धान्तने कालादिभेदस्य इति सङ्ग्रहः कृतः। बुद्धिदेशकाल इति एकं समस्तपदमत्र निवेशितं वर्तते। यथा विवरणस्य अनुमाने दलकृत्य काले एकेन वाक्येन दलप्रयोजनम् उक्तम्, श्रुतप्रकाशिकायां तु विस्तरेण दलप्रयोजनं प्रदर्शितम्। अस्तु, अत्र कारणात् कार्यस्य अनन्यत्वं न सम्भवति विलक्षणबुद्धिबोध्यत्वात्। तन्तवः इति कारणं व्यपदिश्यते, पटः इति कार्यं व्यपदिश्यते। व्यपदेशः तथा भवतु, बुद्धिः तथा वर्तते। पटः इति बुद्धिर्वर्तते, तन्तवः इति बुद्धिर्वर्तते, विलक्षणबुद्धिबोध्यत्वं वर्तते। अनुमानं कथं? कार्यं कारणात् भिन्नम्
कार्य विषयक कारणं कार्यं कारणात् भिन्नं कारणविषयक बुद्धिविलक्षण बुद्धिविषयत्वात् इति। अनन्तरं शब्दभेदः व्यपदेशभेदः तन्तु निर्दिश्य तन्तवः इति वदति पटं निर्दिश्य पटः इति वदति। एवं कार्यभेदः अपि वर्तते। कार्यभेदः घटेन उदकम् आह्रियते मृत्पिण्डेन उदकाहरणं कर्तुं न शक्यते। मृदा कुड्यं निर्मीयते घटेन कुड्यं निर्मातुं शक्यते वा? कालभेदः पूर्वकालं हि कारणम् अपरकालं कार्यं सर्वैरपि ज्ञायते। कार्यमेव पूर्ववर्ती कारणं भवति। पूर्ववर्तित्वं तु सर्वैरपि अङ्गीक्रियते। तर्हि कार्यं कारणात् भिन्नं कारणभिन्नकालत्वात् किम्? पूर्वकालं नाम पूर्वकालवर्ती इत्यर्थः। पूर्वकालवर्ती पूर्वकालः यस्य तत् कालशब्दः पुल्लिङ्गे किल एतत् पुल्लिङ्गे वर्तते। आकारभेदः वर्तते। पिण्डाकारं कारणं कार्यं घटः पृथुबुध्रोदराकारम्। अनन्तरं मृदि वर्तमानायामेव घटो नष्ट इति व्यवहारः वर्तते। घटः नष्टः अनन्तरं मृत्युम् आगतम्। तस्मिन् समये घटो नष्टः इति व्यवहारः वर्तते। यदि मृद्घटयोः अभेदः तर्हि मृदि सत्यां घटो नष्ट इति व्यवहारः न भवति। कार्यं कारणात् भिन्नं कारणसत्ताकालीन नाशप्रतियोगित्वात् व्यवह्रियते इत्युक्तं तथापि नाशप्रतियोगित्वमात्रं हेतुः भवितुमर्हति। संख्याभेदश्च वर्तते। अत्र अनुमानानि विविच्य ज्ञातव्यानि इति इच्छा अस्ति चेत् न्यायसिद्धान्ते त्रिभुजस्वामिभिः अनुमानानि लिखितानि। संख्याभेदश्च वर्तते। बहवः तन्तवः एकः पटः। 10 अनुमानानि भवन्ति वा इति भवन्तः गणयन्तु। कारकव्यापारवैयर्थ्यञ्च यदि कारणमेव यदि कार्यं तर्हि कारकव्यापारेण साध्यं किं भविष्यति? ज्ञातं वा? यदि मृदेव घटः तर्हि किमर्थं कुलालादिः व्याप्रियते? सत्यपि कार्ये कार्य उपयोगितया कारकव्यापारेण भवितव्यम् इति चेत् कार्यम् अस्त्येव मृदि तथापि कार्य उपयोगितया कारकव्यापारः क्रियते चेत् तर्हि सर्वदा कारकव्यापारः क्रियताम्। घटे जातेपि कारकव्यापारः भवतु। सत्यपि कार्ये कारकव्यापारः अपेक्षते चेत् घटे दृश्यमाने सत्यपि घटार्थं कारकव्यापारः भवतु। केचित् किञ्चित् चित्तविक्षोभवन्तः तालम् अस्ति किल तालस्य पिधानानन्तरम् अपि पुनः पुनः पिधानं कुर्वन्तः भवन्ति। तादृशः दृष्टः वा? कवाटस्य पिधानं कुर्वन्ति। पिधानं कृत्वा वयं तु उपरतः भवामः। ते तु पुनः पिधानं कुर्वन्ति। तदनावश्यकं किल?
सर्वस्य सर्वदा सत्त्वेन नित्यानित्य अविभागश्च दशमो हेतुः। पूर्वं तथा सत्यामेव मृदि घटो नट इति व्यवह्रियते तत्र तस्य कालभेदस्य चेत् भेदः कालभेदः इत्यपि उक्तं। कालभेदस्तावत् भिन्नकालकत्वमस्ति किल, तद् पूर्वकालमस्ति तस्य पूर्वकालः अस्य उत्तरकालः इति एतावदेव उक्तम्। अत्रापि कालघटैकमेव हेतुरुच्यते। यदि ऐक्यं स्यात् तर्हि मृदि सत्यां कथं घटो नष्टः भवति? मृद्द्रव्ये सति घटो नष्टः कथं भवति? तत्र कार्यकारणयोः स्वभावः वर्तते पूर्वापरकालः इति तत्पूर्वम् उक्तं। तर्हि कथं भवति उच्यताम्? कथं भवति तत् कथं भवति? तत् कथं भवति? न भवति किल तदभावसमानकालीनत्वम् इति तथा अस्ति वा? भिन्नकालीनत्वम् इत्यस्य नाशः अन्तर्गतो वा? भिन्नकालीनत्वम् इत्यत्र भिन्नकालीनत्वम् उत्पत्तिघटितत्वम् उच्यते। नाशप्रतियोगित्वम् इति कथं नाशप्रतियोगित्वम् उच्यते। एवं तत्र उत्पत्तिमादाय भिन्नकालीनत्वम् कारण सत्ता भिन्नकालीन उत्पत्ति मत्वा अत्र नाशप्रतियोगित्वादित्युच्यते। एवं विभागः। दशमः हेतुः नित्यानित्यविभागः न स्यात् इति। एतद् दशहेतवः अत्र उक्तः। अन्तिमहेतुः नित्यानित्यविभागश्च न स्यात् इति। अत्र सांख्यः पूर्वपक्षं करोति कार्यकारणयोः ऐक्यमेव, कारणे एव पूर्वं कार्यमासीत्, अनभिव्यक्तमासीत्, कारकव्यापारेण अभिव्यज्यते। अभिव्यक्त्यर्थं कारकव्यापारः अपेक्षितः। यथा अत्र प्रकोष्ठे बहवः पदार्थाः सन्ति। यदि दीपः नास्ति तर्हि ते पदार्थाः अभिव्यक्ताः न भवन्ति। न हि दीपेन एते पदार्थाः उत्पादिताः, अभिव्यक्ताः एव इति। नित्यानित्यविभागः अपि च नित्यानित्यविभागोऽपि अत्र भविष्यति। पश्यन्तु, कारकव्यापारसार्थक्यं, नित्यानित्यविभागः, घटः अनित्यः इत्युच्यते। यदि घटः पूर्वमेव आसीत्, घटस्य नित्यत्वं कथम् इति चेत्, घटस्य अनित्यत्वं कथम् इति चेत् अभिव्यक्तिम् आश्रित्य अनित्यत्व व्यपदेशः। तत्र खण्डनं करोति तार्किकः। अभिव्यक्तेः अभिव्यक्त्यन्तरापेक्षत्वे अनवस्थानात्, अनपेक्षत्वे कार्यस्य नित्योपलब्धिप्रसङ्गात्, तदुत्पत्त्याभ्युपगमे च असत्कार्यवादप्रसङ्गात् त्रयः अंशाः उच्यन्ते। इयम् अभिव्यक्तिः कारकेण निष्पाद्या इत्युच्यते। तर्हि अभिव्यक्तिः उत्पद्यते किल, अभिव्यक्तिः उत्पद्यते चेत् असत्कार्यवादः, अभिव्यक्तिरपि अभिव्यज्यते इत्युक्तौ अनवस्था। अभिव्यक्तिः उत्पद्यते चेत् पूर्वोक्तदोषः। अभिव्यक्तेः उत्पत्त्यभावे अभिव्यक्त्यन्तरमेव यदि स्वीक्रियते तर्हि अनवस्था भवति। न अभिव्यक्तिः अभिव्यक्त्यन्तरं नापेक्षते इति चेत् तर्हि अभिव्यक्तिर्नित्या इति भविष्यति। अभिव्यक्तिः नित्या भविष्यति तर्हि नित्यमेव अभिव्यक्तिः स्यात्, नित्यमेव कार्योपलब्धिः स्यात्।
अभिव्यक्तेः उत्पत्तिः यदि स्वीक्रियते तर्हि असत्कार्यवादः। किञ्च कारकव्यापारः अभिव्यञ्जकश्चेत् घटार्थेन कारकव्यापारेण करकादेनपि अभिव्यक्तिः प्रसृज्यते। अत्र सम्यक् प्रश्नं करोति। कारकव्यापारः निष्पादकः इति वयं वदामः। कारकव्यापारः अभिव्यञ्जकः इति चेत् तर्हि कारकव्यापारः कः? कुलालः, घटचक्रादि भ्रमणं, दण्डचक्रादि भ्रमणं, तत्र हस्तेन मृदादेः तत्र किं भवति? एकीकरणं, विभक्तीकरणं, व्यवस्थापनं, जलस्य योजनं, एतत् सर्वं किल कारकव्यापारः। एते सर्वेपि कारकव्यापारः यदि अभिव्यक्तिं कुर्युः, कस्य? घटस्य अभिव्यक्तिं कुर्युः, तर्हि पटं कुतः नाभिव्यञ्जयन्ति? घटार्थम् आरोपितः दीपः पटं नाभिव्यञ्जयति वा? घटार्थं कश्चित् दीपः आरोपितः, घटप्रकाशार्थम्। अयं दीपः तत्र वर्तमानं पटं न अभिव्यनक्ति वा? इदं तु साङ्ख्यस्य यतः तत्र न भवति। लोके अभिव्यञ्जकः किं करोति? सर्वम् अभिव्यञ्जयति किल। साङ्ख्यमतं खण्डयति, साङ्ख्यमतं खण्डयति। तु मृति यद् वर्तते तस्यापि कार्यान्तरस्य अभिव्यक्तिः स्यादिति एव वापयितुं शक्यते। तदेव उच्यते। पटस्य तु न भवति। शरावादे खलु पटमपि अभिव्यञ्जयेत्। मृदि नास्ति एव किल पटः। भवतः तु मृदपि कारकगोष्ठ्यां किल अन्तर्गतः। कारकं सर्वमपि किं करोति? अभिव्यञ्जनं किल करोति। यदि उत्पादयति इत्युच्यते तर्हि अन्या स्थितिः। उत्पादयति इति भवता नोच्यते किल। तदेव वदति, न हि घटार्थम् आरोपितः प्रदीपः करकादीन् अभिव्यनक्ति। अतः असतः कार्यस्य उत्पत्तिहेतुत्वेनैव कारकव्यापारस्य अर्थवत्त्वं वक्तव्यम्। अतः सत्कार्यवादः भवदभिमतो वा साङ्ख्याभिमतो वा न सिद्ध्यति इति तार्किकः पृच्छति। काणादाः प्राहुरितारभ्य प्रचलति। तत्र काचन व्यवस्था अस्ति इति कुत्र अभिव्यक्तौ दीपः किं करोति? किं समीपस्थं पदार्थमेव अभिव्यनक्ति, न तु दूरस्थं पदार्थं। तद्वत् अत्र यदा हस्तेन एतादृश कारकव्यापाराः प्रचलन्ति, क्रियते, समीपस्थः न भवति पटः इति भवता वक्तव्यं। तथा किल वक्तव्यं। तत्र समीपस्थः यः कोऽपि पदार्थः कार्यपदार्थः न भवति वा? पटः समीपस्थः इति मध्ये कश्चित् पटः पार्श्वे स्थापितः। अयं पटः घटार्थेन कारकव्यापारेण अभिव्यक्तः इति वक्तुं शक्यते वा? पार्श्वे स्थापितः इति मन्यता न भवति किल। घट अभिव्यक्तिकाले कश्चित् पटः तत्रैव आनीतः इति मन्यते। तत्र वक्तुं न शक्यते वा? प्रश्नः कः? व्यापारः प्रश्नः। तत्र किम् अभिव्यञ्जकत्वम् इति चेत् भवता व्यवस्था तु नोक्ता। अभिव्यञ्जकानां स्वभावः कथं वर्तते तद्रीत्या प्रश्नः क्रियते। साङ्ख्यः अस्य उत्तरमेव वक्तुं न शक्नोति मया नोच्यते। साङ्ख्यरीत्या यदि वयं पश्यामः तैः उत्तरं किञ्चित् वक्तुं शक्येत। एवं भवता उत्तरं वक्तव्यम्। कारकव्यापारः यत्र कृतः वर्तते तत्र वर्तमानं कार्यमेव अभिव्यज्यते। मृदि कारकव्यापारः सर्वोऽपि वर्तते, मृदि वर्तमानं कार्यं किम्? तदेव अभिव्यज्यते इत्युच्यते चेत् तदानीं पुनः यतैः पृच्छेत तर्हि
शरावः कुतः नाभिव्यज्यते इति तदेव पृष्टं शरावः कुतः नाभिव्यज्यते इति प्रश्नः तदानीमपि वर्तते मृदि घटवत् शरावत् वर्तते किल एवं प्रश्नपरम्परा भवेत् इयं युक्तिस्तु तथा किं भवति सुदर्शा नास्ति दुर्धर्षा इयं युक्तिः दुर्धर्षा नास्ति पुनः प्रश्नः भवति इयं युक्तिः दुर्धर्षा इत्यस्य को अर्थः इदं तु चालयितुं न शक्यते अत्र उक्ता युक्तिः अत्र तार्किकं प्रति प्रश्नः क्रियते यदि भवान् असत्कार्यवादम् अङ्गीकरोति तर्हि नियतकारण उपादानं कुतः घटः अपेक्षितः स च घटः मृदपेक्षया अत्यन्तं भिन्नः तर्हि घटार्थं मृदेव उपादीयते इति कुतः घटार्थं तन्तूनाम् उपादानं कुतः नास्ति यथा मृदपेक्षया घटः अत्यन्तं भिन्नः तद् तत्त्वपेक्षयापि घटः अत्यन्तं भिन्नः अत्यन्तभिन्नत्वाविशेषे घटार्थं मृदेव उपादीयते तन्तुः नोपादीयते इति व्यवस्था कथम् एतदेव चेत् तत्र कारणशक्तिनियमः स्वीक्रियते तत्र शक्तिः अत्रैव वर्तते मृद्येव शक्तिरस्ति अन्यत्र नास्ति मृद्येव शक्तिरस्ति अन्यत्र सा शक्तिः नास्ति इति स्वीक्रियते मृद्येव शक्तिः वर्तते अन्यत्र सा शक्तिः नास्ति शक्तिर्नाम तार्किकमते कारणत्वमेव तत्रैव कारणत्वमस्ति इदञ्च कारणत्वम् उपलब्धिव्यवस्थाप्यम् इति कथञ्चित् वक्तव्यम् तत्र पुनः पृच्छति असत्कार्यवादिमतेपि कारकव्यापारः नोपपद्यते उत्पत्तेः प्राक् कार्यं नास्ति कार्यादन्यत्र कारकव्यापारः कर्तव्यः वर्तते अन्यत्व अविशेषात् तन्तौ कारकव्यापारः भवतु कार्यादन्यत्र कारकव्यापारः भवेत् तर्हि अन्यत्वाविशेषात् तन्तुगतकारकव्यापारेण घटोत्पत्तिरपि प्रसज्यते घटोत्पत्तिरपि प्रसज्यते इति नैवम् यत्कार्योत्पादनशक्तं यत्कारणं तद्गतकारकव्यापारेण तत्कार्योत्पत्तिसिद्धे एव यत्कार्य उत्पादनशक्तं यत् कारणं तद्गतकारकव्यापारेण तत्कार्यम् उत्पद्यते इति स्वीक्रियते अत्राहुः कारणात् अनन्यत् कार्यम् कारणात् कार्यम् अनन्यत् भवति अत्राहुः इत्यनेन शाङ्करमतम् उच्यते शाङ्करमतम् आश्रित्य नैयायिकमतखण्डनं क्रियते कारणात् अनन्यत् कार्यं भवति शाङ्करः वदन्ति कथम् इति चेत् परमार्थतः कारणं व्यतिरिक्तं कार्यं नाम किञ्चित् नास्ति एते सर्वेपि कार्यविशेषाः एते सर्वेपि कार्यविषयकाः व्यवहाराः अविद्यानिबन्धनाः अविद्यया कार्याणि जायन्ते अविद्यया घटपटादिव्यवहाराः जायन्ते अतः कारणभूतात् मृद्द्रव्यात् घटादिषु विकारेषु उपलभ्यमानात् व्यतिरिक्तं घटशरावादिकार्यं व्यवहारमात्रावलम्बनं मिथ्या कारणभूतं मृद्द्रव्यमेव सत्यं तथा निर्विशेषतन्मात्रात् कारणभूतात् ब्रह्मणा अन्यः अहङ्कारादिव्यवहारालम्बनः कृत्स्नः प्रपञ्चो मिथ्या इति वदन्ति
अयमाशयः मृद्द्रव्यं वर्तते। मृद्द्रव्यात् घटशरावादिः विकारः जायते। तत्र घटशरावादिः विकारः यदा उपलभ्यते तत्र उपलभ्यते तदानीं घटशरावादिकार्यं मिथ्या इति सिद्धं। कथं? घटशरावादिः व्यावर्तमानः मिथ्या भवति। सर्वत्र मृत् अनुवर्तमानः सत्यं भवति। सर्वत्र मृत् अनुवर्तमानः सत्यं भवति। मृद्घटादिः घटशरावादिः विकारः व्यावर्तमानः असत्यः भवति। एवं ब्रह्मणः कारणभूतात् निर्विशेषात् अन्ये ये अहंकारादि व्यवहार आलम्बनः प्रपञ्चः सर्वोऽपि मिथ्या इत्युच्यते। कारणभूतं सन्मात्रं ब्रह्मैव सत्यम्। तस्मात् कारणव्यतिरिक्तं कार्यं नास्ति इति कारणात् अनन्यत् कार्यम्। इदं ज्ञायते वा? भवता प्रष्टुं शक्यते केन उक्तं भोः तत्र मृद्द्रव्यात् भिन्नः घटशरावादिः विकारः मिथ्या इति एकः प्रश्नः आगच्छति। द्वितीयः प्रश्नः व्यवहारमात्रालम्बनम् इति कथं वक्तुं शक्यते? मातृशब्देन सत्यत्वव्यावृत्तिः क्रियते। व्यवहारार्थं भवति, परमार्थता इदं नास्ति। घटशरावादि इति किल भवता उच्यते। तत्र किं प्रमाणम् इति प्रश्नः भवति वा न वा? व्यवहारमात्रालम्बनत्वं कथम् इति एकः प्रश्नः। तदेव तस्य प्रश्नस्य जागरूकत्वादेव घटशरावादेः मिथ्यात्वं कथम् इति प्रश्नोऽपि वर्तते। प्रश्नः वर्तते वा न वा? तत्समाधानम् अग्रे वक्ष्यति सः। न च वाक्यं शुक्तिकारजतादीनामिव घटादिकार्याणामपि असत्यत्व अप्रसिद्धे दृष्टान्तानुपत्तिः। दृष्टान्तः एव अनुपन्नः। शुक्तिकारजतादीनाम् इव घटादिकार्याणाम् असत्यत्वम् अप्रसिद्धम्। शुक्तिकारजतम् असत्यमिति लोके प्रसिद्धिर्वर्तते। घटः असत्यः इति प्रसिद्धिर्नास्ति। घटः असत्यश्चेत् घटे क्रियमाणः पाकः असत्यः। पाकानन्तरं यद् सिद्धं भवति अन्नं तदपि असिद्धं। तद्भोजनमपि असिद्धं स्यात्, असत्यं स्यात्। यतस्तत्रापि युक्त्या मृद्द्रव्यमात्रमेव सत्यतया व्यवस्थाप्यते। तत्रापि युक्त्या मृद्द्रव्यमात्रमेव सत्यमिति व्यवस्थाप्यते। तदतिरिक्तं तु युक्त्या बाध्यते। का युक्तिः? अनुवर्तमानत्वं व्यावर्तमानत्वं च। रज्जुसर्पादिषु हि अनुवर्तमानस्य अधिष्ठानभूतस्य रज्ज्वादेः सत्यता स्वीक्रियते। व्यावर्तमानस्य सर्पभूतल अम्बुधारादेः असत्यत्वं दृष्टं वर्तते। तद्दृष्टान्तेन घटशरावादीनाम् असत्यत्वं स्थाप्यते। एवञ्च प्रपञ्चः सर्वोऽपि असत्यः। अपि च आत्मा सन् तस्य विनाशः न भवति। असतः शशंशाणादेः उपलब्धिर्नास्ति। उपलब्धिविनाशयोगी वर्तते प्रपञ्चः। प्रपञ्चः उपलभ्यते, नाशप्रतियोगी च वर्तते। नाशप्रतियोगी च वर्तते। एवञ्च उपलब्धिविनाशयोगी शशंशाणादेः उपलब्धिर्नास्ति। आत्मनः विनाशो नास्ति। उपलब्धिविनाशयोगी अयं प्रपञ्चः
सदभ्याम् भिन्नः विलक्षणः इति गम्यते। अनिर्वचनीयं चेत् शुक्तिकारचितादिवत् मिथ्यैव। तस्य शुक्तिकारचितस्य अनिर्वचनीयत्वं प्रतीतिबाधाभ्यां सिद्धम्। सच्चेत् न प्रतीयेत, सच्चेत् न बाध्येत, असच्चेत् न प्रतीयेत। प्रतीतिबाधाभ्यां सदसद्भिन्नत्वं शुक्तिकारचितस्य गृहीतं। तद्वत् घटस्यापि अनिर्वचनीयत्वं वक्तव्यम्। घटः जगतः, घटः नाम जगत्, जगतापि अनिर्वचनीयत्वं वक्तव्यम्। अनिर्वचनीयत्वे उपलब्धिविनाशयोगित्वं नियामकम्, उपलब्धिविनाशयोगित्वं नियामकम्। असत्यत्वे तावत् व्यावर्तमानत्वं नियामकम्।